ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु शैशिकप्रकरणे भवामः। अस्माकं क्रमे अस्य शैशिकप्रकरणस्य दशमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः विभाषा कुरुयुगन्धराभ्याम् इति। तत्र कुरु अपि च युगन्धर इत्यस्मात् शब्दात् वुञ् इति प्रत्ययः भवति। स च प्रत्ययः शैशिके अर्थे भवति। कौरवकः कौरवः, यौगन्धरकः यौगन्धरः इति विकल्पेन रूपाणि तत्र साधितानि। ततः परं मद्रवृद्योः कन् इति सूत्रं पठितं। तत्र मद्रशब्दात् वृजिशब्दात् च वुञ् प्रत्ययः भवति। तत्र मद्रेषु जातः मद्रकः, वृजिषु जातः वृजिकः इति उदाहरणद्वयं साधितं। ततः परं कोपधादण इति सूत्रम् अस्माभिः पठितं। तत्र महिषिक इति शब्दात् माहिषिक इति वुञि सति अस्माभिः प्रयोगः साधितः। एवं किल। ततश्च तत्र अस्माभिः नैव तत्र माहिषिक इत्येव शब्दः स्वीकृतः, परन्तु तत्र जातः इत्यस्मिन् अर्थे अणप्रत्ययेन माहिषिकः इत्येव रूपं सिद्धं भवति। तदनन्तरं सूत्रं पठितं कच्छादिभ्यश्च। तत्र कच्छादिगणे ये शब्दाः पठिताः तेषां पाठः कृतः। तत्र च कच्छादिगणे पठितेभ्यः देशवाचकेभ्यः शब्देभ्यः वुञ् प्रत्ययः भवति। तस्य अर्थः नैव अणप्रत्ययः भवति इति तस्य अर्थः वुञः सः अपवादः। काच्छः सैन्धवः इति रूपद्वयं तत्र साधितम्। अन्येऽपि शब्दाः दृष्टाः गणस्थाः। तदनन्तरं सूत्रं पठितं मनुष्यतत्स्थयोर्वुञ् इति। तत्र मनुष्य नाम कच्छादिगणे यदि तत्र मनुष्यवाचकः शब्दः अथवा कच्छादिगणे नैव एवम् अर्थः। कच्छादिगणे पठितेभ्यः शब्देभ्यः वुञ् प्रत्ययः भवति यदि मनुष्यः तत्र विवक्षितः भवति तत्तद् जनपदे जनपदस्य अथवा तस्मिन् मनुष्ये कश्चन तत्र वर्तते अथवा मनुष्यस्थः कश्चन विषयः वर्तते तद्वक्तुं वा तत्र अणप्रत्ययः भवति। कच्छे जातादिः काच्छको मनुष्यः इति पठितं। काच्छकं हसितं तद् हसितं काच्छके एव भवति इति कृत्वा तत्रापि वुञः विधानं पठितं। ततः प्रत्युदाहरणं तत्र दृष्टं मनुष्ये इति किं काच्छो गौः इति। तदनन्तरम् अपदात् साल्वात् इति सूत्रम् अस्माभिः पठितम्। अपदातौ साल्वात् इत्यस्य साल्वशब्दस्य कच्छादित्वात् वुञ् सिद्धे तत्र नियमार्थमिदं सूत्रम् इत्युक्तं। नाम अपदातावेव इति। तत्र साल्वको ब्राह्मणः इति उदाहरणं दृष्टं। प्रत्युदाहरणं तु अपदातौ किं साल्वः पदातिर्व्रजति इति। ततः परं तत्र सूत्रं पठितं गोयवाग्वोश्च इति। साल्वे यः गौः तस्मिन् अर्थे अथवा सम्बन्धिनी या यवागुः अथवा तत्र भवा या यवागुः इत्यस्मिन् अर्थे अपि तत्र साल्वशब्दात् वुञ् प्रत्ययः भवति। कच्छाद्यणो अपवादः इत्युक्तं। साल्वको गौः, साल्विका यवागुः, साल्वमन्यत् इति तत्र उदाहरणप्रत्युदाहरणचर्चा कृता। तदनन्तरं गर्तोत्तरपदाच्छः इति सूत्रं पठितं। तत्र देशे अभिधेये गर्तोत्तरपदात् शब्दात् शैशिकः
तत्र छप्रत्ययः भवति, अणः सह अपवादः भवति। वृकगर्तीयम् इति तत्र उदाहरणं दृष्टं। ततः च उत्तरपदग्रहणं बहु च पूर्वनिरासार्थम् इति तत्र अस्माभिः दृष्टं यत् बहुगर्त इत्यस्मात् तु तत्र छप्रत्ययः न भवति। कुतः? गर्तोत्तरपदत्वं तत्र नास्ति, तत्र विशेषेण विचारः कृतः। तदनन्तरं गहादिभ्यश्चः इति सूत्रम् अस्माभिः आरब्धं। तत्र गहादिगणप्रत्ययेभ्यः शब्देभ्यः छप्रत्ययः भवति, गहीयः इति एकं रूपं तत्र साधितं। तत्रैव एकं गणसूत्रम् अस्माभिः पठितं, मुखपार्श्वतसोर्यः, क्षन्तव्यः, मुखपार्श्वतसोर्लोपश्च इति। नाम तसन्तः यः मुखशब्दः, तसन्तश्च यः पार्श्वशब्दः, तस्मात् तत्र छप्रत्ययः भवति। अपि च मुखतस् पार्श्वतस् इत्यनयोः द्वयोः सकारस्यापि लोपः भवति। पार्श्वतीयं मुखतीयं पार्श्वतीयम् इत्यादीनि इति रूपद्वयम् अत्र सिद्ध्यति। समीचीनं। तत्र सिद्धान्तः अपि अस्माभिः पठितः कश्चन। अव्ययानां भमात्रेटि लोपस्य अनित्यतां ज्ञापयितुमिदम् इति। एवं खलु, नाम मुखतीयम् इति खलु निर्मातव्यं। तर्हि तसन्ताः तु अव्ययाः, तसन्तानि अव्ययानि भवन्ति शब्दस्वरूपाणि। अतः तत्र मुखतस् इत्यत्र नाम अव्ययानां भमात्रेटि लोपः इत्यनेन एव अस् इत्यस्य लोपः भवितुमर्हति खलु। मुखतीय इति सिद्ध्यत्येव खलु। कुतः? प्रकृते सकारस्य लोपानन्तरं पुनः अकारस्य लोपानन्तरं पुनः मुखतीयं पार्श्वतीयम् इति साध्यते इति चेत् अव्ययानां भमात्रेटि लोपः इति यत्पूर्वं पठितं तस्य तु अनित्यता एव भवति, नित्यता न भवति। अत एव आरातीयः इत्यादीनि रूपाणि सिद्ध्यन्ति, शाश्वतीयः इत्यादीनि च सिद्ध्यन्ति। तेषु अव्ययेषु तत्र लोपो न भवति इति अस्माभिः तत्र पूर्वं सिद्धान्तः विस्तरेण पठितः ज्ञातश्च। समीचीनं। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् अस्माभिः पठितः। आम्, तसन्तयोरेतयोरन्त्यस्य लोपश्च चाच्छः असम्भवादत्र जनपदस्येति न सम्बध्यते इत्युक्तं। सम्यक्। एतावान् विषयः अस्माभिः गतपाठे पठितः। अयञ्च दशमः पाठः, गतपाठः अस्य शैषिकप्रकरणस्य प्रवृत्तः। इदानीं तावत् एकादशः पाठः अस्य शैषिकप्रकरणस्य तत्र भवति आरब्धः। अत्र वयं गणसूत्रम् एकम् इतोपि पठामः अधुना। तच्च गणसूत्रम् इत्थं भवति, कुकुजनस्य परस्य च इति। तत्र कथयति व्याख्याता गणसूत्रमिदं। सम्यक्। आम्, कथितः पाठः एकादशः पाठः एषः आरब्धः भवति, क्षन्तव्यः। पुनः मया एव विस्मृतम्, अतः पुनः एकवारम् उक्तवान्। भवतु नाम। कथयति गणसूत्रमिदं, नाम इदं गणसूत्रं भवति। कस्मिन् गणे पठितं सूत्रम् इति चेत् गहादिगणे पठितम् इदं सूत्रं भवति। कः अर्थः अस्य सूत्रस्य इति चेत् जनपदशब्दस्य परशब्दस्य च कुगागमः स्यात् इति अर्थः। चाच्छः च गणसूत्रे च इति पठितं खलु, नाम छ इत्यपि भवति। नाम यस्मिन् गणे इदं सूत्रं पठितं तत्र यः प्रत्ययः विहितः सः प्रत्ययः अपि प्रकृते भवति। अपि च जनपदशब्दस्य परशब्दस्य च कुगागमः भवति। कुक् कित्, अतः कित्वात् अन्तावयवः भवति इत्यपि तत्र ज्ञेयम्। सम्यक्। अग्रे उच्यते अत्रापि देशः इति न सम्बध्यते इति।
एवं किल। नाम देशः इत्यस्य सम्बन्धः प्रकृते नास्ति। कुतः? असम्भवात्। यथा शब्देन सह कश्चन देशस्य जनवाचकः कश्चन देशः अथवा तत्र परवाचकः कश्चन देशः न स्यात्, अतः न सम्बध्यते इति। समीचीनम्। अस्तु, तर्हि रूपं साधनीयं किं? जनकीयम् अपि च परकीयम् इति रूपद्वयम् अस्माभिः साधनीयं वर्तते। जनानाम् इदम् इति विग्रहः कर्तव्यं जनकीयम् इत्यत्र। परस्य इदम् अथवा परेषाम् इदम् इति वा विग्रहः परकीयम् इत्यत्र कर्तव्यम्। सम्यक्। छ प्रत्ययः जन छ, पर छ, जन पर अनयोः द्वयोः कुगागमः कित्वा तन्तावयवः। कुकः क इत्येव अवशिष्यते। ककारः इति संज्ञकः, उकारस्तत्र उच्चारणार्थः। अतः जनकीय परकीय, जनकीय परकीय, ततः सुप्रत्ययः, तस्य अनादेशः पूर्वरूपत्वं विधाय जनकीयं परकीयम् इति रूपद्वयं तत्र भवति सिद्धं। सम्यक्। ततश्च अग्रे पुनः गणसूत्रम् अत्र वर्तते। यथा बृहद्गणः एषः अस्माभिः ह्यः पठित एव। तत्र सूत्रमेवं देवस्य च कथयति व्याख्याता। इदमपि गणसूत्रं, नाम इदमपि गणसूत्रमेव वर्तते। कथयति चात् कुक्छश्च, नाम प्रकृते च इति यः पठितः तेन कुगागमः च प्रत्ययश्च भवति इति। अतः देव छ कुगागमः, देव क छ स्थाने ईयादेशः, आयनीयः इत्यादिना। देव क ईय, देवकीय, ततः सुप्रत्ययः, तस्य अनादेशः देवकीयम् इति तत्र भवति रूपं सिद्धम्। समीचीनम्। ततः अग्रे व्याख्याता इतोपि किञ्चित् कथयति। देवाज्ञम् इत्यस्यापवादः प्रथमे एव प्रकरणे अस्माभिः देवाज्ञम्, तत्र ऐं सति दैवं, ञै सति दैव्यम् इति रूपद्वयं खलु साधितं। तस्य अयम् अपवादः। एवं खलु। अतः देवकीयम् इति रूपं सिद्ध्यति। तत्र भिन्ने अर्थे अपत्यादयः अर्थाः तत्र गृहीतुं शक्यन्ते। शैषिके अर्थे तु देवकीयम् इति तत्र विग्रहः दर्शनीयः, नाम इति रूपं साधनीयम्। तत्र देवानाम् इदम् इत्यादिषु अर्थेषु दैवकीयम् इति प्रयोक्तव्यम्। अग्रे कथयति दैवानुग्रहः इति भाष्यप्रयोगात् दैवम् इत्यपि साधु इति। दैवानुग्रहः इत्यपि तत्र दृश्यते भाष्ये। तर्हि तत्र देवस्य अयम् अनुग्रहः इत्यस्मिन् एव अर्थे दैवः इति शब्दः प्रयुक्तः तस्मिन् समस्तपदे। अतः भाष्यप्रयोगसामर्थ्यात् इदमपि साधुः भवति इति तत्र उच्यते व्याख्यात्र। मूले तु अयं विचारः नास्ति। इतोपि तत्र उच्यते स्वस्य च, एवं किल। तत्र वस्तुतः इदमपि गणसूत्रमेव भवति। तत्र कः अर्थः तदेव गहादित्वात् छः कुक्च इति कथयति। नैव स्वकीयम् इति कथयति। कथयति व्याख्याता गहादित्वात् छः कुक्च इति, नाम स्वशब्दः गहादिगणे पठितः, अतः तस्मात् छ प्रत्ययः भवति, कुगागमः भवति। स्वक ईय, स्वकीय, छकारस्य ईयादेशः। कथयति अग्रे व्याख्याता स्वशब्दोऽपि गहादिः आगमशास्त्र अनित्यत्वात् स्वीयम्। अस्तु,
स्वशब्दोऽपि गहादिः इति कथयति, परन्तु मम सविधे यत् पुस्तकमस्ति तत्र पादटिप्पण्यां सम्पादकः किमपि लिखति तत् पश्यामि। स्वार्थिककन्नन्तात् स्वशब्दात् गहादेः आकृतिगणत्वात् छः। स्वार्थिकः कन् प्रत्ययः भवति, कस्मात् स्वशब्दात् स्वक, ततः गहादेः आकृतिगणत्वात् छ प्रत्ययोऽपि भवति इति मनोरमा तत्त्वबोधिन्यौ इति। नाम तत्त्वबोधिन्यामपि इत्थं वर्तते, प्रौढमनोरमायामपि इत्थं वर्तते। गहादौ तु स्वस्य च इति नोपलभ्यते। आम्, स्वस्य च इति यत् सूत्रं वर्तते तत् सूत्रं गहादिगणे न लभ्यते, परन्तु एषः नाम तत्र मूले पाठः दृश्यमानः वर्तते। तर्हि मूले यः पाठः दृश्यमानः वर्तते तस्य कः अभिप्रायः? तस्य अयमेव अभिप्रायः यत् क्वचित् सूत्रत्वेनापि अस्य दर्शनं जायते, नाम गणसूत्रत्वेनापि इत्यर्थः। परन्तु गणसूत्रत्वेन इदं न दृश्यते किल, समस्या एषा अस्ति। अत एव तत्र तत्त्वबोधिन्यां मनोरमायाञ्च अयं विषयः उक्तः यत् इदं तत्र प्रकारान्तरेण साधनीयं। स्वशब्दात् स्वार्थिकः कप्रत्ययः विधेयः, ततः स्वक इति शब्दस्य स्वार्थिककप्रत्ययान्तस्य गहादिगणयन्त्रभावः कर्तव्यः, ततः परं स्वकीय इति रूपं तत्र साधनीयम्। सम्यक्, बहु नाम व्याख्याता कथयति स्वशब्दोऽपि गहादिः अग्रे कथयति विशेषम् आगमशास्त्र अनित्यत्वात् स्वीयम्। आगमशास्त्रं नाम तदेव प्रकृते अस्माकं व्याकरणे यत् आगमशास्त्रं वर्तते तत् किम् इदमेव, नाम कुगागमः, टिदागमः, किदागमः, मिदागमः इत्यादयः आगमाः सन्ति खलु, तेषाम् अनित्यत्वं वर्तते। नाम नित्यतया प्रवर्तन्ते एव इति नास्ति। अतः क्वचित् अयं कुगागमः नापि भवति, अतः स्वीयम् इति कथयति। परन्तु स्वीयम् इति स्वार्थिकः कप्रत्ययः न कृतश्चेदपि प्रकारान्तरेणापि सिद्ध्यति। तदर्थं प्रकृतगणे स्वस्य च इति गणसूत्रमेव कर्तव्यम् इत्यपि नास्ति। सम्यक्। ततः पुनः एकं गणसूत्रम् अत्र पठ्यते। तच्च गणसूत्रम् इत्थं भवति, वेणुकादिभ्यश्छण्वाच्यः इति। एवं किल। तद्विषये अयं तु न किमपि कथयति, अस्माकं व्याख्याता। गणसूत्रम् अस्ति इति कृत्वा मूले निर्देशः दृश्यते। तत्त्वबोधिनिकारोऽपि अस्मिन् विषये न किमपि कथयति। इदानीं वेणुकादयः एते के इति जिज्ञासा जायते वा न वा? अपि च वेणुकादिभ्यश्छणवाच्यः इति अत्र गणसूत्रत्वेन मम पुस्तके तत्र दृश्यते। गसु इति विलिख्य तत्र संख्या लिखिता वर्तते। अन्यत्रापि पाठं पश्यन्नस्मि चेत् गणसूत्रम् इति विलिख्य 91तमी संख्या तत्र लिखिता वर्तते प्रकृते मम सविधेऽपि। गणे तु इदं वचनं न दृश्यते। पुनः एकः व्याख्याता पूर्वं गणसूत्रत्वेन निर्देशं ददाति, अग्रे कथयति इदं वार्तिकम् इति कथयन्नस्ति अग्रे। एवं खलु, गणसूत्रेषु अथवा गणेषु वार्तिकानि न पठ्यन्ते खलु, तत्र तु सूत्राणि पठ्यन्ते। अतः तत्र इतोपि अधिकस्पष्टतायै भाष्यं द्रष्टव्यं, यतः गणे गहादिगणे इदं वचनं न दृश्यते। व्याख्यातृभिः इदं व्याख्यातं न दृश्यते। आधुनिकैः व्याख्यातृभिः इदं व्याख्यातं वर्तते, परन्तु मूलपाठकरणसमये गणसूत्रमिति लिखन्ति, व्याख्यासमये वार्तिकमिति लिखन्तः सन्ति। तत् कथं वा युज्यते? साम्यं खलु स्यात् वचने। अतः अत्र
अधिकप्रामाण्याय इदं वार्तिकं वा गणसूत्रं वा तदर्थं सकृत् अस्माभिः महाभाष्यं तत्र उद्घाट्य द्रष्टव्यं। भवतु नाम सद्यः तु वचनम् अस्माकं पुरतः गणसूत्रत्वेन वर्तते वा वार्तिकत्वेन वर्तते वा अस्माभिः तस्य व्याख्यानं कर्तव्यं। वेणुकादिभ्यः वेणुकः आदौ येषाम् अथवा आदिः येषां ते वेणुकादयः तेभ्यः वेणुकादिभ्यः छण् इति प्रथमान्तं पदं वेणुकादिभ्यः इति पञ्चम्यन्तं छण् इति प्रथमान्तं पदं वाच्यः इति प्रथमान्तं भवति। ततः तस्य अर्थः कः नाम वेणुकादिगणे पठितेभ्यः शब्देभ्यः शैषिकच्छण् प्रत्ययः भवति इति। एवं खलु। किञ्च एते वेणुकादयः अत्रापि नाम अस्य कश्चन अवान्तरगणः स्यात् गहादेः इत्यपि न दृश्यते। एवं खलु। तत्र अस्माभिः ये केऽपि शब्दाः पठिताः गतपाठे तत्र अहं पुनः सूक्ष्मेक्षणं कुर्वन् अस्मि। तत्रापि वेणुकादयः एते शब्दाः तु न दृश्यन्ते। भवतु नाम। तर्हि तत्र वेणुकादिगणे के शब्दाः तत्तु द्रष्टव्यं। भवतु कदाचित् अत्र यानि उदाहरणानि दत्तानि तानि एव स्युः वा इति द्रष्टव्यं। प्रकृते उदाहरणं दत्तं वैणुकीयं वेणुकाज्जातम् अथवा वेणुके भवम् इति इत्यस्मिन् अर्थे वेणुः नाम वंशवृक्षः। वेणुरेव वेणुकः अथवा वेणुकं सम्यक्। अतः वेणुकाज्जातः इत्यस्मिन् विग्रहे वेणुक इत्यस्मात् छण् इति प्रत्ययः। छणनित् अतः आदिवृत्तिः भवति। वैणुक छ इयादेशः वैणुक इय ककारोत्तरवर्तिनः अकारस्य लोपः वैणुक इय वैणुकीय इति रूपं वैणुकीय इत्यस्मात् सुप्रत्ययः तस्य अमादेशः पूर्वरूपादिकं विधाय वैणुकीयम् इति रूपं सिद्धं भवति। समीचीनं। ततः वैत्रकीयम् इति अग्रिमं रूपं भवति। तत्र वेत्रकाज्जातम् इति विग्रहः कर्तव्यः। वंशस्य एव तत्र भागविशेषः वेत्रकम् इत्युच्यते। हिन्दीभाषायां बेन्त् इति कथयन्ति। तर्हि वेत्रकाज्जातम् इति विग्रहे अत्र छण् प्रत्ययः आदिवृत्तिः ईयादेशः अलोपः वैतृक् इय वैत्रकीय वैत्रकीयम् इति सिद्ध्यति। एकमितोपि उदाह्रियते ग्रन्थकारेण औत्रपदकीयम् उत्तरपदकस्य इदम् अथवा उत्तरपदके भवम् अपेक्षानुसारम् अथवा प्रसङ्गानुसारं तत्र विग्रहः कर्तव्यः। अतः उत्तरपदशब्दात् छण् प्रत्ययः उत्तरपदकशब्दात् छण् प्रत्ययः आदिवृत्तिः इयादेशः अलोपः औत्तरपदक इय औत्तरपदकीय सु अं पूर्वरूपादिकं विधाय औत्त्रपदकीयम् इति रूपं तत्र सिद्धं भवति। सम्यक्। तर्हि प्रकृते यानि उदाहरणानि प्रदत्तानि वर्तन्ते तेषाम् उदाहरणानामेव प्रकृते सन्दर्भः अथवा ते एव नाम एतेषु उदाहरणेषु येभ्यः प्रत्ययेभ्यः तावत् येभ्यः शब्देभ्यः तावत् ये प्रत्ययाः विहिताः ते प्रत्ययाः तत्र अस्माभिः नाम त एव प्रत्ययाः नाम ते एव शब्दाः येभ्यः अत्र छण् इति प्रत्ययः विहितः ते एव शब्दाः अस्मिन् गणे अन्तर्भाव्याः तेषामेव प्रकृते अन्तर्भावः कर्तव्यः। यतः वेणुकादिः गणः न दृश्यते न चात्रापि उल्लेखः कृतो दृश्यते। भवतु नाम भाष्यं तु एकवारं द्रष्टव्यं। भाष्ये अपि यदि नास्ति तर्हि काशिका सकृत् द्रष्टव्या तत्र स्यात्। तत्रापि यदि नास्ति तर्हि तु चिन्त्यः अयं गणः इदञ्च वचनं। भवतु नाम परन्तु निश्चयेन स्यादेव। अतएव
तत्र ग्रन्थकारेण लिखितं बहु। एतावान् विषयः गहादिगणे गहादिभ्यश्च इति सूत्रगतः भवति। अपि च यद्यपि अन्येपि अत्र बहवः शब्दाः सन्ति, प्रयोगानुसारम् अन्येषामपि शब्दानाम् अत्र अन्तर्भावः कर्तुं शक्यते, नास्ति क्लेशः। अतः वयं छप्रत्ययविधानद्वारा अन्येषामपि रूपाणां तत्र निर्माणं कर्तुं शक्नुमः एव। समीचीनम् इति इदं सम्पन्नं, नाम इदं सूत्रं सम्पन्नम्। इदानीम् अग्रिमं सूत्रं प्रविशामः। अष्टात्रिंशदधिकशततमं सूत्रं गहादिभ्यश्च इति आसीत्। साक्षात् अग्रिमं सूत्रं तत्र 39अधिकशततमं सूत्रं भवति, प्राचाङ्कटादेः इति। तत्र प्राचाम् इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः बहुवचनान्तं भवति। कटादेः इति पञ्चम्यन्तं भवति। कटः आदिः यस्य सः कटादिः, तस्मात् कटादेः। सम्यक्। किं कथयति व्याख्याता? व्याख्याता साक्षात् उदाहरणे प्रविशति। मूले पश्यन्तु, सूत्रार्थं पश्यामः। प्राग्देशवाचिनः कटादेः छः स्यात् इति। एवं खलु? तत्र अग्रे उच्यते, स्पष्टमेव खलु, नाम प्राग्देशवाचकः स्यात् सः शब्दः, अपि च कटादिः स्यात्। नाम तस्य पूर्वपदत्वेन कट इति शब्दः प्रयुक्तः स्यात् इति अग्रे उच्यते। अणोपवादः, तदेव अणत्र प्राप्तः तं प्रबाध्य प्रकृते छप्रत्ययः उच्यते। अपि च गर्तोत्तरपदाच्छः इत्यस्मात् छप्रत्ययस्य अनुवर्तनं भवति, अत एव एतेन छप्रत्ययः उच्यते। ओर्देशे ठञ् इत्यस्मात् ठञ्, शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा इत्यपि सर्वम् अत्र लभ्यते। ततः कटनगरीयम्, कटनगरो नाम प्राच्यो देशः इति तत्र उच्यते। एवं खलु? तत्र कटनगरे भवम्, एवं खलु विग्रहः कर्तव्यः। अथवा कटनगरे जातं, कटनगरज्ञ इति सप्तम्यन्तात् छप्रत्ययः, कटनगर छ ईय, कटनगर ईय, कटनगरीयसु अं पूर्वरूपादिकं विधाय कटनगरीयम् इति सिद्ध्यति। सम्यक्। ततः राज्ञः कच इति अग्रिमं सूत्रं। गतसूत्रे एतावानेव तत्र विशेषः ज्ञेयः। राज्ञः कच इत्यस्य पदपरिचयः प्राप्तव्यः। राज्ञः पञ्चम्यन्तं भवति, का इति लुप्त प्रथमाविभक्त्यन्तं भवति, नाम प्रथमाविभक्तिः अत्र लुप्ता वर्तते। च इति अव्ययं भवति। प्रकृते गर्तोत्तरपदाच्छः इत्यस्मात् सूत्रात् छः इत्यनुवर्तते, किञ्च शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा एतेषां च अधिकारः अत्र लभ्यते। समीचीनं। ततः सूत्रस्य अर्थः विधेयः। व्याख्याता तत्र कथयति, राजन् शब्दात् छ स्यात्, नाम छ प्रत्ययो भवति। ककारश्चान्तादेशः, राजन् इत्यस्य ककारान्तादेशोऽपि भवति। राजन् इत्यस्मिन् शब्दे यः नकारः अस्ति तस्य स्थाने ककारः आगच्छति इति। सम्यक्। मूले किं कथयति पश्यन्तु। तत्र उच्यते वृद्धत्वात् छे सिद्धे। राजन् इति शब्दः वृद्धसंज्ञां भजते एव किल।
वृद्धिर्यस्य चामादिस्तद्वृद्धम् इत्यनेन। अतः तत्र कथयति वृद्धत्वाच्छे सिद्धे तत्सन्नियोगेन कादेशमात्रं विधीयते, केवलः कादेश एव प्रकृते विधीयते इति। एवं किल। अतः राजकीयं समीचीनं। तर्हि तत्र तदेव विग्रहः कथं प्रदर्शनीयः इति चेत् राज्ञः इदम् इत्यस्मिन् अर्थे राजन् इत्यस्मात् छप्रत्ययः वृद्धाच्छः इत्यनेन नाम उक्तमेव खलु मूले वृद्धाच्छे सिद्धे नाम वृद्धाच्छः वृद्धत्वात् नाम अस्य वृद्धत्वं वर्तते, अतः वृद्धाच्छः इत्यनेनैव छप्रत्ययः सिद्धः खलु। अतः छप्रत्ययसिद्धे कादेशमात्रमेव अत्र विधीयते। अतः तत्र ककारादेशः क्रियते। एवञ्च कस्य स्थाने नकारस्य स्थाने राजकीय सुप्रत्ययः अं पूर्वरूपादिकं विधाय राजकीयम् इति रूपं दध्यति। समीचीनम् इति एतावान् विषयः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवत्येवं। तत्र वृद्धादकेकान्तखोपधात् इति किल। 40अधिकशततमं सूत्रं राज्ञः कच 41अधिकशततमं सूत्रम् इदं किं वृद्धादकेकान्तखोप पदच्छेदं पश्यामः। प्रकृते वृद्धात् इति एकं पदं पञ्चम्यन्तं भवति। अकेकान्तखोपधात् इति पञ्चमी विभक्तेः एकवचनं भवति। समीचीनं। विग्रहः ज्ञेयः। अकश्च इकश्च अकेकौ तौ अन्ते यस्य सः अकेकान्तः। समीचीनम्। द्वन्द्वगर्भः बहुव्रीहिः अत्र भवति। खकारः उपधा अथवा खः उपधा यस्य सः खोपदः। सम्यक् एवं किल। ततः अकेकान्तश्च खोपधश्च तयोः समाहारद्वन्द्वः अत्र वक्तव्यः। अकेकान्तश्च खोपधश्च अकेकान्तखोपधं तस्मात् अकेकान्तखोपधात् इति। एवं रीत्या समाहारद्वन्द्वसमासः प्रकृते वर्तते। समीचीनम्। तत्र सूत्रार्थं मूले पश्यामः किमुक्तवान् ग्रन्थकारः। अक इक एतदन्तात् नाम यस्यन्ते अक इति श्रूयते अथवा अक इति भवति, यस्यन्ते इक इति भवति। तदन्तात् एतदन्तात् खोपधात् अपि च नाम अकान्तः भवेत् सः शब्दः अथवा इकान्तः भवेत् अथवा सः शब्दः खोपदः भवेत्। किञ्च वृद्धात् इत्यपि उच्यते अग्रे। एवं किल। कर्तोत्तरपदात् छः इत्यस्मात् छः इत्यनुवर्तते, और्देशे ठञ् इत्यस्मात् देशे इत्यनुवर्तते। वृद्धात् इति तु अस्मिन्नेव अस्ति। पुनः शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा इति सर्वमपि लभ्यते। समीचीनं। तर्हि किमुच्यते वृद्धात् नाम सः अकान्तः वृद्धसंज्ञकोऽपि स्यात्, सः इकान्तः वृद्धसंज्ञकोऽपि स्यात्। ततः देशवाचिनः नाम देशवाचकः सः शब्दः स्यात्, ततः छप् प्रत्ययः भवति इत्युच्यते। उदाह्रियते। कथयति मूले ब्राह्मणको नाम जनपदः अकान्तस्य उदाहरणं ददाति। त्रिविधम् उदाहरणं खलु अत्र द्रष्टव्यम् अस्माभिः। अकान्तात् छप् प्रत्ययस्य उदाहरणम्, इकान्तात् छप् प्रत्ययस्य उदाहरणं, खोपदहात् छप् प्रत्ययस्य उदाहरणं। तत्र अकान्तात् छप् प्रत्ययस्य उदाहरणाय आरम्भं करोति
मूले ब्राह्मणको नाम जनपदः, कश्चन जनपदः, तस्य नाम ब्राह्मणकः। ब्राह्मणक इति अस्ति तस्य नाम। तर्हि तत्र पश्यन्तु, अक अस्य अन्ते श्रूयते वा न वा? अक अस्य अन्ते श्रूयते इति कृत्वा अपि च वृद्धसंज्ञा अपि अस्ति, वृद्धिर्यस्य चामादिस्तद्वृद्धम्। अतः वृद्धादकेकान्तकोपदहादित्यनेन सूत्रेण छ प्रत्ययः। ब्राह्मणक छ, छस्य ईयादेशः। ब्राह्मणक ईय, ब्राह्मणक इत्यत्र ककारोत्तरवर्तिनः अकारस्य लोपः। ब्राह्मणक ईय, ब्राह्मणकीय सुप्रत्ययः सस्य रुत्वविसर्गे सति ब्राह्मणकीयः इति प्रयोगः भवति तत्र सिद्धः। समीचीनं। ततः इदानीम् इकान्तस्य उदाहरणं दीयते। व्याख्यात्रा किमुक्तं? ब्राह्मणकीय इति कोपधाणोपवादः छः इति। नाम कोपधात् अणः, कोपधाणपूर्वं पठितः खलु। तस्मात् नाम तस्य अणः अयम् अपवादो भवति इत्यर्थः। समीचीनम्। तत्र एकं सूत्रं कोपधादण इत्येव खलु पठितं, सत्यम्। इदमेव सूत्रं कोपधादण, तत्प्रबाध्य प्रकृते इदं प्रवर्तते इत्यर्थः। भवतु नाम शाल्मलिकीय इति द्वितीयम् उदाहरणम्। इकान्ताच्छस्य उदाहरणं कथयति। शाल्मलिको नाम देशः, एवं खलु। तस्य अन्ते इक इत्यपि श्रूयते, किञ्च वृद्धसंज्ञकोऽपि अयं शाल्मलिक इति शब्दः वर्तते। अतः तस्मात् छ प्रत्ययः तत्र कथयति व्याख्याता, तत्र भवः इत्यर्थः। नाम शाल्मलिके इत्याख्ये देशे, शाल्मलिके भवः यः इति च, अथवा शाल्मलिकः इत्याख्ये देशे भवः यः कथयति। इकान्तोदाहरणमिदं, नाम इकान्तस्य इदम् उदाहरणं भवति इति। तर्हि शाल्मलिक क्षण आदिवृत्तिः शाल्मलिक ईय, शाल्मलिक ईय, शाल्मलिकीय, एवं किल। परन्तु तत्र मूले किञ्चित् इतोपि अर्थविशेषम् उक्तवान्। किं? ब्राह्मणविषये, गत उदाहरणविषये किम् उक्तवान्? ब्राह्मणको नाम जनपदः, तत्र ब्राह्मणाः आयुधजीविनः, यत्र ब्राह्मणाः आयुधजीविनः इति कथयति। आयुधजीविभ्यश्चः पर्वते इति एकम् अग्रे अयं विषयः पठिष्यते, परन्तु सद्यः तद्देशस्य प्रसिद्धिवशात् कथयन् अस्ति। किम्? नाम यत्र ब्राह्मणाः आयुधजीविनः वर्तन्ते, आयुधेन येषां जीवनं भवति, अथवा आयुधैः ये जीवनं कुर्वन्ति यत्रत्याः ब्राह्मणाः, परशुरामसदृशाः। सः आयुधेन जीवति स्म इति न कथयामः, परन्तु आयुधं सः गृह्णाति स्म। तद्वद् तादृशः देशविशेषः यत्रत्याः ब्राह्मणाः आयुधजीविनः भवन्ति। तादृशदेशविशेषे देशवाचकात् अथवा जनपदवाचकात् शब्दात् तत्र छ प्रत्ययः ब्राह्मणैकीयः इति रूपं सिद्ध्यति। भवतु नाम वयं तु अग्रिमे उदाहरणे प्रविष्टाः स्मः, परन्तु गते उदाहरणे एषा काचित् पङ्क्तिः मत्तः त्यक्ता अभूत्, सा पुनः उक्ता, तावदेव। समीचीनं। ततः तर्हि तत्र शाल्मलिकीयः इति उदाहरणं। शाल्मलिक इति खलु शब्दः, तस्मात् खलु छ प्रत्ययः विहितः। अन्यानि कार्याणि पूर्ववत्, छस्य ईयादेशः, अकारलोपः, आदिवृद्धिः। शाल्मलिक ईय, शाल्मलिकीय सुप्रत्ययः सस्य रुत्वे विसर्गे सति शाल्मलिकीयः इति रूपं तत्र भवति सिद्धम्। कथयति कोपधाणपवादः, नाम कोपधादन इत्यनेन सूत्रेण यः तत्र अणविधीयते, यतः अयं शाल्मलिक इति शब्दोऽपि तत्र कोपधत्वं भजते किल।
अतः कोपधादण इत्यस्मात् यद् अण् इति अण् इति यः प्रत्ययः प्रकृते प्राप्तः तत् प्रबाध्ये प्रकृते छः प्रत्ययः विधीयते। समीचीनम्। इदानीं खोपधादपि छ प्रत्ययः भवति। तदग्रे कथयति। उदाहरति किम्? अयोमुखीयः। एवं खलु? अयोमुखे भवः। अयोमुखे इत्याख्ये जनपदे जातः वा भवः वा इत्यादि तत्र शैषिके अर्थे विवक्षिते। अयोमुखे इत्यस्मात् शब्दात् छप् प्रत्ययः ईयादेशः अलोपः अयोमुखीय सुप्रत्ययः सस्यऋत्वविसर्गे सति अयोमुखीयः इति रूपं सिद्धं भवति। सम्यक्। ततः तत्र उच्यते बाहिकग्रामेभ्यश्च इति ठञ्ठयोरपवादश्छः इति। नाम तेन सूत्रेण प्रकृते बाहिकग्रामत्वात् अयोमुखशब्दात् ठञ् अपि च ञठप्रत्ययः प्राप्तः आसीत्। तत्प्रत्ययद्वयं ठञ् ञठञ्च प्रबाध्य प्रकृते छप् प्रत्ययः प्रवर्तते इत्यर्थः। सम्यक्। इति अयं कश्चन विशेषः वृद्धादकेकान्तखोपधात् इति सूत्रगतः भवति। समीचीनम्। ततः अग्रिमं सूत्रम् अत्र भवति। कन्थापलदनगरग्रामह्रदोत्तरपदात् इति। सूत्रस्य तत्र पदपरिचयः कर्तव्यः। प्रकृतसूत्रे एकमेव पदम् अस्ति। कन्थापलदनगरग्रामह्रदोत्तरपदात् पञ्चमी विभक्तेः एकवचनं तद्भवति। विग्रहः कार्यः। किं कथयति इति चेत् नैव विग्रहः तु अस्माभिरेव कर्तव्यः। कन्था च पलदश्च नगरञ्च ग्रामश्च हृदश्च एवं किल। कन्था पलदनगरग्रामह्रदाः इतरेतरयोगद्वन्द्वः भवति। ते के कन्था पलदनगरग्रामह्रदाः उत्तरपदानि यस्य तत् अथवा उत्तरपदं यस्य तत् कन्थापलदनगरग्रामहृदोत्तरपदं तस्मात् कन्थापलदनगरग्रामहृदोत्तरपदात्। नाम कतिविधः तर्हि अत्र शब्दाः अपेक्षिताः इति चेत् कन्थोत्तरपदः शब्दः, पलदोत्तरपदः शब्दः, नगरोत्तरपदः शब्दः, ग्रामोत्तरपदः शब्दः अथवा हृदोत्तरपदः शब्दः अत्र अपेक्षितः। एवं विधाः अत्र पञ्चविधाः शब्दाः अपेक्षिताः वर्तन्ते। तर्हि पञ्च उदाहरणानि अस्माकं पुरतः अत्र लप्स्यन्ते। किं कथयति मूले? पश्यन्तु। कन्थादिपञ्चकोत्तरपदात् पञ्च सन्ति एते, अतः कथयति। नाम कन्थादयः सन्ति ये पञ्च, तानि इमानि पञ्च शब्दस्वरूपाणि उत्तरपदत्वेन भवन्ति यस्य देशवाचकस्य शब्दस्य। तदेव कथयति मूले। कन्थादिपञ्चकोत्तरपदात् देशवाचिनः वृद्धात् सः स्यात्। देशवाचकः सः स्यात्, वृद्धसंज्ञकः स्यात्, तस्मात् छप् प्रत्ययः भवति। सम्यक्। ततः अग्रे कथयति ठञ्ठादेरपवादः। ठञ् प्रत्ययः वाहिकग्रामेभ्यश्च इत्यादिभिः सूत्रैः ठञ् प्रत्ययः ञठ प्रत्ययः च यः इत्यादयः ये प्रत्ययाः प्राप्ताः भवन्ति तेषाम् अयम् अपवादो भवति। कुतः छप् प्रत्ययः इति चेत् तदेव प्रकृते
वृद्धादकेकान्तकोपधात् इत्यस्मात् वृद्धात् इत्यनुवर्तते ओर्देशे ठञ् इत्यस्मात् ठञ् गर्तोत्तरपदाच्छः इत्यस्मात् छ प्रत्ययः अनुवर्तते शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्यादिकं तत्र सर्वं लभ्यते व्याख्याता अग्रे कथयति नगरान्ते रोपधेतोः इति वुञोपवादः इति नाम नगरशब्दः अपि पठितः खलु सूत्रे अतः नगरान्ते तु रोपधेतु यथा रोपधत्वं तस्य वर्तते नगरशब्दस्य अतः वुञ् अत्र प्राप्तः भवति परन्तु तत्प्रबाध्य अथवा तं प्रत्ययं प्रबाध्य प्रकृते छ प्रत्ययः एव भवति इतरत्र कथयति नाम अन्येभ्यः शब्देभ्यः वाहिकग्रामेभ्यश्च इति ठञ्ठोरपवादः इति विवेकः इति सम्यक् तर्हि क्रमशः पञ्च उदाहरणानि अत्र साधनीयानि सन्ति प्रथमम् उदाहरणं दाक्षिकन्थीयम् इति कथं विग्रहः दाक्षिकन्थायां जातः अथवा भवः इत्यादि विग्रहे सति दाक्षिकन्था इत्यस्मात् सप्तम्यन्तात् कन्थापरदनगरहरो ग्रामहरदोत्तरपदात् इत्यनेन सूत्रेण छ प्रत्ययः दाक्षिकन्था ईय आलोपः यस्येति चैत्यनेन दाक्षिकन्थ ईय दाक्षिकन्थीय सु पूर्वरूपादिकं विधाय दाक्षिकन्थीयम् इति रूपं भवति सिद्धम् समीचीनं ततः परम् उदाहरणान्तरं भवति इदं तु कन्थोत्तरपदस्य उदाहरणं दृष्टम् इदानीं फलदोत्तरपदस्य उदाहरणं किमस्ति दाक्षिपरदीयम् दाक्षिपलदे जाता दाक्षिपलदे भवः अथवा जातः इत्यस्मिन् अर्थे दाक्षिपलदशब्दात् अनेन सूत्रेण छ प्रत्ययः दाक्षिपलद छ ईयादेशः दाक्षिपलदीय सु पूर्वरूपं दाक्षिपलदीयम् इति तत्र भवति सिद्धं सम्यक् ततः दाक्षिनगरीयं समीचीनं तत्र दाक्षिनगरे जातः अथवा दाक्षिनगरे भवः इत्याद्यर्थे तत्र अनेन छ प्रत्ययः दाक्षिनगर ईय दाक्षिनगरीय सु पूर्वरूपं दाक्षिनगरीयम् इति सिद्ध्यति सम्यक् नगरान्तोत्तरपदस्यापि उदाहरणं दृष्टम् इदानीं ग्रामोत्तरपदस्य उदाहरणं किं दाक्षिग्रामीयं तर्हि दाक्षिग्रामे जातः बहवः इत्यादि शैषिक अर्थे दाक्षिग्राम छ दाक्षिग्राम ईय दाक्षिग्राम ईय दाक्षिग्रामीय सु पूर्वरूपादिकं विधाय दाक्षिग्रामीयम् इति रूपं तत्र भवति सिद्धं समीचीनं ततः दाक्षिहृदीयं हृदोत्तरपदस्य उदाहरणमग्रे एवं किल दाक्षिहृदे भवः अथवा दाक्षिहृदे जातः इत्याद्यर्थेषु तत्र दाक्षिहृद ईय दाक्षिहृद् ईय दाक्षिहृदीय सु पूर्वरूपं दाक्षिहृदीयम् इति रूपं भवति तत्र सिद्धं सम्यक् ततः अग्रिमं सूत्रं पठ्यते अस्मिन् सूत्रे तावत् अयमेव विशेषः अग्रे भवति सूत्रं पर्वताच्च इति सूत्रे द्वे पदे पर्वतात् च पर्वतात् इति पञ्चम्यन्तं च इति अव्ययम् गर्तोत्तरपदाच्छः इत्यस्मात् छः इत्यनुवर्तते शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वमपि लभ्यते एवं किल सूत्रार्थे विशेषो नास्ति इति कृत्वा उभयत्रापि नोक्तं नाम व्याख्यात्रापि न च मूले किमुच्यते कः सूत्रार्थः द्रष्टव्यः इति चेत् पर्वत इत्यस्मात् शब्दात् शैषिकः छ प्रत्ययः भवति तावदेव सम्यक्
व्याख्याता तु कथयति इत्यादि स्पष्टम्। तत्र कथयति नाम पादटिप्पणिकारः मम पुस्तकस्य सम्पादकः कथयति इत्यादि स्पष्टमिति बालमनोरमाकारेण यत्र स्पष्टम् इत्युक्तं तत्र टिप्पणीं संस्थाप्य कथयति व्याख्याता पादटिप्पणिकारः सम्पादकः कथयति इह मूले टीकायाञ्च इति चतुर्थस्य द्वितीयः पादः इत्याद्यधिकं दृश्यते। कख पुस्तकयोः परं प्रथमपादान्ते तथा लेख अदर्शनात् मूलपुस्तकान्तरेषु अदर्शनात् च सः अत्र उपेक्षितः अस्तु भवतु नास्ति विषयः चिन्तनस्य। अग्रे गच्छामः। तर्हि पर्वताच्च इत्यत्र पर्वतशब्दात् तर्हि पर्वते जातः पर्वते भवः इत्यस्मिन् अर्थे छप् प्रत्ययः। अतः पर्वत छ ईयादेशः पर्वत ईय पर्वतीय सुप्रत्ययः सस्य ऋत्विसर्गे सति पर्वतीयः इति रूपं तत्र भवति सिद्धं। सम्यक्। एतावानेव च अस्मिन् सूत्रे विशेषो भवति। अग्रे अग्रिमं सूत्रं भवति तत्र विभाषा मनुष्ये इति। तत्र विभाषा इति प्रथमान्तं पदं भवति, अमनुष्ये इति द्वितीयं पदं भवति सप्तम्यन्तं। न मनुष्यः अमनुष्यः तस्मिन् अमनुष्ये इति विग्रहः। पर्वतात् तत्र नाम गर्तोत्तरपदाच्छः इत्यस्मात् सूत्रात् छः इत्यनुवर्तते। शेषे ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एतत् सर्वमपि प्रकृते लभ्यते। ततः तत्र उच्यते नाम सूत्रार्थः तु स्पष्टः अस्माभिः नैव, अस्य तु सूत्रार्थः द्रष्टव्यः। मूले उच्यते, व्याख्यात्र ग्रन्थकारेण उच्यते, व्याख्यात्रा तु किमपि नैव उक्तम् अत्र, इदं सूत्रमेव न व्याख्यातम्। अस्तु, किमुच्यते मूले? मनुष्यभिन्ने अर्थे पर्वताच्छः वा स्यात् इति। नाम विकल्पेन छप् प्रत्ययः भवति मनुष्यभिन्नार्थे गम्यमाने। पक्षे अण् नाम पक्षे अण् प्रत्ययोऽपि भवति। सम्यक्। सः औत्सर्गिकः। अतः पर्वते जातः वा मनुष्यभिन्नः, अथवा जातानि पर्वते तानि कानि पर्वतीयानि, पार्वतानि वा फलानि इति उच्यते। नाम फलानि तु मनुष्याः न भवन्ति खलु, मनुष्यभिन्नानि तानि। अतः तत्र विकल्पेन छप् प्रत्ययः, नाम एकस्मिन् पक्षे एव छप् प्रत्ययः, अपरस्मिन् पक्षे तत्र अणप्रत्यय एव भवति। अतः पार्वतीयानि पार्वतानि इति एवं रीत्या तत्र द्वयोः नाम तत्र प्रयोगः भवति। पर्वतीय इत्यस्मात् शब्दात् नपुंसकलिङ्गे बहुवचने फलानि इति रूपं यथा सिद्ध्यति तद्वत् पर्वतीयानि। सम्यक्। पार्वत इत्यस्मात् शब्दात् फलानि इति यथा सिद्ध्यति तथा पार्वतानि इति सिद्ध्यति। तत्र पर्वतशब्दात् छप् प्रत्यये पर्वतीय अणि सति तु पार्वत इति भवति। आदिवृद्ध्यादिकं कृत्वा तच्च वयं जानीम एव। सम्यक्। प्रत्युदाहरति, किं कथयति? अमनुष्ये किं पर्वतीयो मनुष्यः। नाम तत्र मनुष्यवाचकश्चेद् विवक्षितः कश्चन, अथवा मनुष्यः कश्चन विवक्षितः, तर्हि तु छप् प्रत्यय एव पर्वतीयो मनुष्यः इत्येव। आहत्य नाम शैषिके अर्थे पर्वतीय इति प्रयोगस्तु सर्वत्रापि प्रयोक्तुं शक्यते एव।
परन्तु पार्वतः इत्यादिप्रयोगः तत्र न प्रयोक्तुं शक्यते। तर्हि कथं पार्वती इति भवन्तः कथयेयुः इति चेत् पर्वतस्य अपत्यं स्त्री इत्यस्मिन् अर्थे अण्णन्तत्वात् तत्र ञि प्रत्ययः भवति। तत्र भिन्नः अर्थः। अयञ्च तत्र अपत्यार्थः, अयन्तु शैषिकार्थः। सम्यक् भवतु। अपि च पर्वतस्य अपत्यं पार्वतिः पुमान् अपि भवितुम् अर्हति। तत्र अण एव औत्सर्गिकः। तत् क्वचित् पूर्वं पठितम् इति अहं स्मरामि। भवतु नाम इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते कृकणपर्णाद् भारद्वाजे इति। प्रकृतसूत्रे तत्र द्वे पदे भवतः कृकणपर्णात् इति पञ्चमी विभक्तेः एकवचनं भवति। समीचीनं। भारद्वाजे इति सप्तम्यन्तं पदं भवति। भारद्वाज इत्यस्मात् शब्दात्। सम्यक्। तत्र कृकणश्च पर्णश्च कृकणपणं समाहारद्वन्द्वः भवति। तस्मात् कृकणपर्णात् कृकणश्च पर्णश्च कृकणपर्णम् इति पर्णशब्दः तत्र एवं खलु। अतः कृकणपर्णात् कृकणपर्णात् इति नाम शब्दद्वयम् अत्र विवक्षितं वर्तते इत्यर्थः। एवं खलु। कः अर्थः? मूले कथयति भारद्वाजदेशवाचिभ्यां छः नाम भारद्वाजदेशवाचकौ एतौ शब्दौ कौ कृकणशब्दः पर्णशब्दश्च ताभ्यां छ प्रत्ययो भवति। शैषिकः सः। एवं खलु। तर्हि कृकणे जातादिः अथवा कृकणे जातः कृकणे भवः कृकणीयम् अथवा कृकणीयः इत्यपि भवितुमर्हति। कृकणशब्दात् सप्रत्ययः ईया देशः अलोपः कृकण ईय कृकणीय सु अं पूर्वरूपादिकं विधाय कृकणीयम् इति सिद्ध्यति। सम्यक्। पक्षे परणीयं पर्णे जातम् इत्यस्मिन् अर्थे कृकणपर्णात् भारद्वाजे इत्यस्मात् छ प्रत्ययः ईयादेशः। एवं किल। पर्ण ईय पर्ण ईय पर्णीय सु अं पूर्वरूपादिकं विधाय पर्णीयम् इति रूपं सिद्ध्यति। सम्यक्। अग्रे प्रत्युदाहरति भारद्वाजे किं काकर्णं पार्णं। भारद्वाजार्थः न विवक्षितः यदि तर्हि काकर्णम् इत्येव। भारद्वाजदेशविशेषः सः यदि नास्ति भिन्नदेशः कश्चन वर्तते तर्हि तु तत्र भिन्नमेव भवति। तर्हि कृकण इत्यस्मात् शब्दात् औत्सर्गिकः अण एव भविष्यति। कृकण कृकण अण आदिवृद्धिः ऋस्थाने आर् इति वृद्धिः। कार्कण कार्कण अर्थात् यस्य चैतन्येन अकारलोपः कार्कण सु अं पूर्वरूपादिकं विधाय कार्कणम्। एवमेव पर्ण अण पार्णम् इति रूपद्वयं सिद्धं भवति। सम्यक्। एवञ्च मित्राणि एतावान् विषयः अस्मिन् सूत्रे अस्माभिः पठितः। एवञ्च प्रकृते चतुर्थाध्यायस्य अयं द्वितीयः पादः अपि समाप्तः भवति। तत्रापि अवधानं भवद्भिः कर्तव्यम्। इतः अग्रे तृतीयस्य पादस्य आरम्भः भवति चतुर्थाध्यायस्य। सम्यक्। अतः द्वितीयस्य पादस्य सूत्राणि तावता एतावता समाप्तानि भवन्ति। अस्तु। तृतीयस्य पादस्य सूत्राणां शैषिके अर्थे येषाम् अन्तर्भावः प्रकृते भवति तानि सूत्राणि वयं तेषां सूत्राणाम् आरम्भम् अग्रिमे पाठे करिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैशिकप्रकरणस्यास्य 11 पाठः अयं सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।